ॐ श्री गणेशाय नमः। ॐ श्री सरस्वत्यै नमः। ॐ श्री गुरुभ्यो नमः। समस्तजनकल्याणे निरतं करुणामयं नमामि चिन्मयं देवं सद्गुरुं ब्रह्मविद्वरं यो अन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम् श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् पूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकिकोकिलम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनम्। Pranams to the Lord. Pranams to all the Mahatmas in tonight's Valmiki Ramayana session. First and foremost, a warm greeting of a Hindu New Year that starts today, celebrated by different names, Yugadi, Gudi Padwa, Cheti Chand. And also it's a day when Vasanta Navratri starts, Chaitra Navratri. So it's a Hindu New Year, the month of Chaitra begins today, the change of the season, the spring season commences. A lot of new beginnings that happens today. So may in this year we have deeper sadhana and may Lord uplift us for a higher spiritual experiences. May our awareness expand and melt into the universal oneness. Hello, everyone. So we have completed 39 sargas. We are still in Talakanda, only long way to go to complete it. We are heading into the 40th straight away without any delay. Let us start. So please volunteer. Okay, so what we will do is we'll do the first three together, huh? देवतानां वच श्रुत्वा देवतानां वचः श्रुत्वा भगवान् वै पितामहः भगवान् वै पितामहः प्रत्युवाच सुसन्त्रस्तान् प्रत्युवाच सुसंस्त्रस्तान् प्रत्युवाच सुसंस्त्रस्तान् प्रत्युवाच सुसंस्त्रस्तान् Sun, not sound. Tra is there, right? Ta. When ta is there, the anuswara will become na. Santrastan. संत्रस्तान् प्रत्युवाच सुसंस्त्रस्तान् कृतान्तबलमोहितान् कृतान्तबलमोहितान् यस्येयं वसुधा कृत्स्ना यस्येयं वसुधा कृत्स्ना वासुदेवस्य धीमतः वासुदेवस्य धीमतः महिषी माधवस्यैषा महिषी माधवस्यैषा देव भगवान् प्रभुः स एव भगवान् प्रभुः कापिलं रूपमास्थाय कापिलं रूपमास्थाय धारयत्यनिशन्धराम्
धारयत्यनिशन्धराम् तस्य कोपाग्निना दग्धाः तस्य कोपाग्निना दग्धाः तस्य भविष्य- कोपाग्निना दग्धाः भविष्यन्ति नृपात्मजाः भविष्यन्ति नृपात्मजाः देवतानां वच श्रुत्वा भगवान् वै पितामहः प्रत्युवाच सुसंत्रस्तान् कृतान्तबलमोहितान् यस्येवं वसुधा कृत्स्ना वासुदेवस्य धीमतः महिषी माधवस्यैषा स एव भगवान् प्रभुः कापिलौ रूपमास्थाय निशन्धराम् तस्य कोपाग्निना दग्धा भविष्यन्ति नृपात्मजाः दग्धाः. Hearing the representation of the gods, the venerable Brahma replied as follows to the gods, who were greatly alarmed and had been thrown into confusion by the might of the sons of Sagara, who had brought about the destruction of living beings on large scale. This goddess Earth is a consort of the all-wise Lord Vishnu, the spouse of Lakshmi, the goddess of fortune, to whom this entire globe belongs. Assuming the form of Kapila, the same Almighty Lord incessantly supports the earth by dint of his yogic power. The sons of Sagara will be shortly consumed by the fire of his wrath. देवतानां वच श्रुत्वा भगवान् वै पितामहः प्रत्युवाच सुसन्त्रस्तान् कृतान्तबलमोहितान् यस्येयं वसुधा कृत्स्ना वासुदेवस्य धीमतः महिषी माधवस्यैषा स वै भगवान् प्रभुः कापिलं रूपमास्थाय धारयत्यनिशन्धराम् तस्य कोपाग्निना दग्धाः भविष्यन्ति नृपात्मजाः पृथिव्याश्चापि निर्भेदः पृथिव्याश्चापि निर्भेदः दृष्ट एव सतानतः दृष्ट एव सनातनः सतानतः इति रिटन् सनातनः सतानतः इट्स् रिटन् दृष्ट एव सनातनः सना और सता सनातनः that is what written in here okay Nikhila ji in your book what is it सतानतः वर्षसि पृथिव्याश्चापि निर्भेदः सतानता only will keep सतानतः okay मेरी किताब में भी यही पृथिव्याश्चापि निर्भेदः पृथिव्याश्चापि निर्भेदः दृष्ट एव सतानतः दृष्ट एव सतानतः सगरस्य च पुत्राणाम् सगरस्य च पुत्राणाम् विनाशो दीर्घदर्शिनाम् विनाशो दीर्घदर्शिनाम् पितामहवच श्रुत्वा पितामहवच श्रुत्वा त्रयस्त्रिंशदरिन्दमाः त्रयस्त्रिंशदरिन्दमाः देवाः परमसंहृष्टाः देवाः परमसंहृष्टाः पुनर्जग्मुर्यथागतम् पुनर्जग्मुर्यथागतम् सगरस्य च पुत्राणाम् सगरस्य च पुत्राणाम्
प्रादुरासीन् महास्वनः प्रादुरासीन् महास्वनः पृथिव्यां भिद्यमानायाम् पृथिव्यां भिद्यमानायां निर्घातसमनिस्वनः। निर्घातः समनिस्वनः पृथिव्याश्चापि निर्भेदः दृष्ट एव सतानतः सागरस्य च पुत्राणां सागरस्य च पुत्राणां विनाशो दीर्घदर्शिनां पितामहवच श्रुत्वा त्रयस्त्रिंशदरिन्दमाः देवाः परमसंहृष्टाः पुनर्जन् सगरस्य च पुत्राणां प्रादुरासीन् महास्वनः पृथिव्यां भिद्यमानाय निर्घातसमनिस्वनः। The excavation of, I'm reading. The excavation of the earth invariably takes place in every kalpa, and the destruction of the sons of Sagara too is foreseen by men possessing a long range of vision. Hence, there is no occasion for grief on this account either. Hearing the reply of Brahma, the progenitor of the entire creation, the gods, 33 in number, all capable of subduing their enemy, returned extremely delighted to their respective abode the way they had come. The 33, see the asterisk marked down. The 33 principal gods are the 8 Vasus, the 11 Rudras, the 12 Adityas, and the 2 Ashwani Kumars. So please remember this, mark it, and just memorize that part. And while the earth was being excavated at the hands of Sagara's sons, there arose a terrific sound like that of a thunderstorm. पृथिव्याश्चापि निर्भेदः दृष्ट एव सतानतः सगरस्य च पुत्राणां विनाशो दीर्घदर्शिनां पितामहवच श्रुत्वा त्रयस्त्रिंशदरिन्दमाः देवाः परमसंहृष्टाः पुनर्जग्मुर्यथागतं सगरस्य च पुत्राणां प्रादुरासीन् महास्वनः पृथिव्यां भिद्यमानायां निर्घातसमनिस्वनः ततो भित्त्वा महीं सर्वां कृत्वा चापि प्रदक्षिणम् कृत्वा सहिताः सागराः सर्वे पितरं वाक्यमब्रुवन् परिक्रान्ता मही सर्वाः सत्त्ववन्तश्च सूदिताः देवदानवरक्षांसि पिशाचोरगपन्नगाः न च पश्यामहेष्वन्ते अश्वहर्तारमेव च किं करिष्याम भद्रन्ते बुद्धिरत्र विचार्यताम् ततो भित्त्वा महीं सर्वां कृत्वा चापि प्रदक्षिणम् सहिताः सागराः सर्वे पितरं वाक्यमब्रुवन् परिक्रान्ता मही सर्वाः सत्त्ववन्तश्च सूदिताः देवदानवरक्षांसि पिशाचोरगपन्नगाः न च पश्यामहेष्वन्ते
अश्वहर्तारमेव च किं करिष्याम भद्रन्ते बुद्धिरत्र विचार्यताम्. Having walked around the whole earth and excavated it too, all the sons of Sagara then sought the presence of their father and jointly made the following submission to him. The entire globe has been circumambulated and excavated, and powerful gods, demons, and augurs, fiends, serpents, and nagas destroyed by us. Yet we have neither been able to trace the horse nor the stealer of the horse. What shall we do now? May your benign look descend on us, and let a further plan of action be thought for us in this matter. ततो भित्त्वा महीं सर्वां कृत्वा चापि प्रदक्षिणं सहिताः सागराः सर्वे पितरं वाक्यमब्रुवन् परिक्रान्ता महीं सर्वाः सत्त्ववन्तश्च सूदिताः देवदानवरक्षांसि पिशाचोरगपन्नगाः न च पश्यामहेष्वन्ते अश्वहर्तारमेव च किं करिष्याम भद्रन्ते बुद्धिरत्र विचार्यताम् तेषां तद्वचनं श्रुत्वा तेषां तद्वचनं श्रुत्वा पुत्राणां राजसत्तमः राजसत्तमः समन्युरब्रवीद्वाक्यम् समन्युरो रघुनन्दन समन्युरब्रवीद्वाक्यम् I said. हरि ओम् ब्रवीद्वाक्यम् सगरो रघुनन्दन सगरो रघुनन्दन भूय खनत भद्रं वः भूय खनत what is happening भूय खनत भद्रं वः भूय खनत भद्रं वः विभेद्य वसुधातलम् My God, what a mess now today's session is. We'll give a try for 5 minutes, otherwise we will stop today's class. From morning it is like that. So why to stress ourselves, no? Yes, Varshaji. And not hear also properly and not enjoy. These are things to be enjoyed actually. So we'll give 5 minutes, 8:23. We'll wait till 8:30. If it is continuing, it continues. But let's say again, if it disconnects, then you all can just exit and then I'll come back to this. And then next week we'll do it from beginning. You should enjoy this. We'll wait 5 minutes. We'll wait. If it is improving, God alone knows. भूयः खनत भद्रं वः भूयः खनत भद्रं वः भद्रं वः Not audible, right? I'm not audible. Suddenly You are, Varshaji. It's good now. You're I audible. think even Lalita ji's net is bad, so it is not matching. I think your net is also very bad. भूयः खनत भद्रं वः भूयः खनत भद्रं वः विभेद्य वसुधातलम् विभेद्य वसुधातलम् अश्वहर्तारमासाद्य
अश्वहर्तारमासाद्य कृतार्थाश्च निवर्तत। कृतार्थाश्च विवर्तत। पितुर्वचनमासाद्य पितुर्वचनमासाद्य सगरस्य महात्मनः। सगरस्य महात्मनः षष्टिः पुत्रसहस्राणि षष्टिः पुत्रसहस्राणि रसातलमभिद्रवन्। रसातलमभिद्रवन्। These three. तेषां तत्वचनौ श्रुत्वा पुत्राणां राजसत्तमः समन्युरब्रवीत् वाक्यम् सगरो रघुनन्दन भूयः खनत भद्रं वः विभेद्य वसुधातलम् अश्वहर्तारमासाद्य कृतार्थाश्च निवर्तत। पितुर्वचनमासाद्य सगरस्य महात्मनः षष्ठ्यः पुत्रसहस्राणि रसातलमभिद्रवन्। Hearing the aforesaid submission of those princes, O son of Raghu, Sagara, the noblest of kings, angrily replied as follows: May prosperity attend you. Excavate the earth further, and breaking it open, trace the stealer of the horse, and return only when you have accomplished your purpose. Bowing to the command of their high-souled father Sagara, the 60,000 princes dug their way into Rasatala. तेषां तद्वचनं श्रुत्वा पुत्राणां राजसत्तमः समन्युरब्रवीद् वाक्यं सगरो रघुनन्दन भूयः खनत भद्रं वः विभेद्य वसुधातलम् अश्वहर्तारमासाद्य कृतार्थाश्च निवर्तत। पितुर्वचनमासाद्य सगरस्य महात्मनः षष्टिः पुत्रसहस्राणि रसातलमभिद्रवन्। हन्यमाने ततस्तस्मिन् तदृशुः पर्वतोपमम् तदृशुः पर्वतोपमम् दिशागजं विरूपाक्षम् दिशागजं विरूपाक्षम् आरयन्तं महीतलम् धारयन्तं महीतलम् सपर्वतवनां कृत्स्नाम् सपर्वतवनां कृत्स्नाम् पृथिवीं रघुनन्दन पृथिवीं रघुनन्दन धारयामास शिरसा धारयामास शिरसा विरूपाक्षो महागजः विरूपाक्षो महागजः यदा पर्वणि काकुत्स्थ यदा पर्वणि काकुत्स्थ विश्रमार्थं महागजः विश्रमार्थं महागजः खेदाच्चालयते शीर्षम् खेदाच्चालयते शीर्षम् शीर्षम् भूमिकम्पस्तदा भवेत् भूमिकम्पस्तदा भवेत् खन्यमाने ततस्तस्मिन् तदृशः पर्वतोपमम् दिशागजं विरूपाक्षम् धारयन्तं महीतलम् सपर्वतवनां कृत्स्नाम् पृथिवीं रघुनन्दन धारयामास शिरसा विरूपाक्षो महागजः यदा पर्वणि काकुत्स्थ विश्रामार्थं महागजः विश्रमार्थं महागजः खेदाचालयते शीर्षम् भूमिकम्पस्तदा भवेत्. Okay, thank you, Lalita ji. Next 15 verses will be for Nikhila ji. Even while the earth was being further tunneled, they saw a sequel to that excavation, an elephant huge as a mountain, Virupaksha by name,
guarding the eastern quarter and supporting the globe. The great elephant Virupaksha, O sign of Raghu, supported on his head the entire globe, including the mountains and forests. Whenever from exhaustion, O sign of Kakutstha, the great elephant shakes his head for the sake of relief, a convulsion of the earth's surface ensues. हन्यमाने ततस्तस्मिन् ददृशुः पर्वतोपमम् विशागजं विरूपाक्षं धारयन्तं महीतलम् सपर्वतवनां कृत्स्ना पृथिवीं रघुनन्दन धारयामास शिरसा विरूपाक्षो महागजः यदा पर्वणि काकुत्स्थ विश्रमार्थं महागजः खेदाच्चालयते शीर्षम् भूमिकम्पस्तदा भवेत्. Halfway through the chapter, Mithilaji come and complete the rest of it. Tetam pradakṣinam krutva Tetam pradakṣinam krutva Dishapalam mahagajam Dishapalam mahagajam Manayanto hite Rama Manayanto hite Rama Jagmurbhitva rasatalam Jagmurbhitva rasatalam Tatah purvan disham bhitva Tatah purvan disham bhitva Dakshinam bibhiduh punaha Dakshinam bibhiduh punaha bibhiduh Dakshinam bibhiduh punaha Dakshinasyaamapi dishi Dakshinasyaamapi dishi Dadrishuste mahagajam Tadrushuste mahagajam Mahapadmam mahatmanam Mahapadmam mahatmanam Sumahat parvatopamam Sumahat parvatopamam Shirasadharayantangam Shirasadharayantangam Vismayan jagmuruttamam Vismayan jagmuruttamam Tetam pradakṣinam krutva dishapalam mahagajam manayanto hite Rama jagmurbhitva rasatalam tatah purvan disham bhitva dakshinam bibhiduh punaha dakshinasyaamapi dishi dadrushuste mahagajam mahapadmam mahatmanam Sumahat parvatopamam shirasadharayantangam vismayan jagmuruttamam. walking clockwise around that great elephant guarding the quarter and thereby showing their respect to him, O Rama, they tunneled their way through Rasatala indeed. Having pierced the eastern quarter, they then penetrated the southern quarter too. And in the southern quarter again, they found the great elephant, Mahapadma, endowed with colossal body, resembling a huge mountain, and supporting the earth on his head, and experienced great wonder. Tetam pradakṣinam krutva dishapalam mahagajam manayanto hite Rama jagmurbhitva rasatalam tatah purvan disham bhitva dakshinam bibhiduh punaha dakshinasyamapi dishi dadrushuste mahagajam Mahapadmam mahatmanam sumahat parvatopamam shirasadharayantanga vismayan jagmuruttamam Tetam pradakṣinam krutva Tetam pradakṣinam krutva sagarasya mahatmanaha sagarasya mahatmanaha Shashtif putra sahasrani shashtif putra sahasrani Paschimam bibhidurdisham Paschimam bibhidurdisham paschimam bibhidurdisham Paschimāyāmapi dishi paschimāyāmapi dishi Mahantamachalopamam mahantamachalopamam Dishāgajam saumanasam Dijagajam saumanasam Dadrishuste mahabalaha Yadrushuste mahabalaha
ते तं प्रदक्षिणं कृत्वा ते तं प्रदक्षिणं कृत्वा पृष्ट्वा चापि निरामयम् पृष्ट्वा चापि निरामयम् अनन्तः समुपाक्रान्ता अनन्तः समुपाक्रान्ता दिशं सोमवतीं तदा दिशं सोमवतीं तदा ते तं प्रदक्षिणं कृत्वा सगरस्य महात्मनः षष्टिः पुत्रसहस्राणि पश्चिमां बिभिदुर् पश्चिमां बिभिदुर्दिशम् पश्चिमायामपि दिशि महान्तमचलोपमं दिशा गजं सौमनसं ददृशस्ते महाबलाः ते तं प्रदक्षिणं कृत्वा पृष्ट्वा चापि निरामयम् खनन्तः समुपाक्रान्ता दिशौ सोमवतीं तदा Walking around the elephant from left to the right as a mark of respect, the 60,000 sons of high soul Sagara penetrated the western quarter. In the western quarter, too, those very mighty princes beheld the great elephant guarding that quarter, Saumanasa by name, that resembled a mountain in size. Walking around the elephant clockwise and inquiring after his welfare, they then dug their way into the north quarter, presided over by the moon god. ते तं प्रदक्षिणं कृत्वा सगरस्य महात्मनः षष्टिः पुत्रसहस्राणि पश्चिमां बिभिदुर्दिशं पश्चिमायामपि दिशि महान्तमचलोपमं दिश गजं सौमनसम् ददृशस्ते महाबलाः ते तं प्रदक्षिणं कृत्वा पृष्ट्वा चापि निरामयम् खनन्तः समुपाक्रान्ता. We should do plural, I think, over there. खनन्तः समुपाक्रान्ताः दिशं सोमवतीं तदा. I'm not sure about the visarga. Let it be. उत्तरस्यां रघुश्रेष्ठ उत्तरस्यां रघुश्रेष्ठ ददृशुर्हिमपाण्डुरम् ददृशुर्हिमपाण्डुरम् भद्रं भद्रेण वपुषा भद्रं भद्रेण वपुषा धारयन्तं महीमिमाम् धारयन्तं महीमिमाम् समालभ्य ततः सर्वे समालभ्य ततः सर्वे कृत्वा चैनं प्रदक्षिणम् कृत्वा चैनं प्रदक्षिणम् षष्टिः पुत्रसहस्राणिम् षष्टिः पुत्रसहस्राणिम् विधिदुर्वसुधातलम् बिभिदुर्वसुधातलम् ततः प्रागुत्तराङ्गत्वा ततः प्रागुत्तरां गत्वा सागराः प्रथितान् दिशम् सागराः प्रथितान् दिशम् रोषादभ्यखनं सर्वे रोषादभ्यखनन् सर्वे पृथिवीं सगरात्मजाः पृथिवीं सगरात्मजाः उत्तरस्यां रघुश्रेष्ठ ददृशुर्हिमपाण्डुरं भद्रं भद्रेण वपुषा धारयन्तं महीमिमाम् समालभ्य ततः सर्वे कृत्वा चैनं प्रदक्षिणं षष्टिः पुत्रसहस्राणिं बिभिदुर्वसुधातलं ततः प्रागुत्तरां गत्वा सगराः प्रतितान् दिशं रोषदभ्यखनन् सर्वे. सागराः प्रथितान् दिशम् रोषादभ्यखनं सर्वे. So I couldn't get that. रोषादभ्यखनन् सर्वे पृथिवीं सागरात्मजाः सगरात्मजा सगरात्मजाः पृथिवीं सगरात्म रोषादभ्यखनन् सर्वे पृथिवीं सगरात्मजाः. In the north, O chief of the Raghus, they saw Bhadra, the elephant guarding that quarter, white as snow, supporting this globe on his beautiful body. Touching the elephant and walking round him from left to right, all 60,000 princes set about digging the earth once more. Proceeding in celebrated northeasterly direction, presided over by Lord Shiva,
and as such held sacred for all holy undertakings, all the sons of Sagara continued digging the earth in an agitated mood. Uttarasyaam Raghushreshtha dadrushurhima panduram भद्रं भद्रेण वपुषा धारयन्तं महीमिमां समालभ्य ततः सर्वे कृत्वा चैनं प्रदक्षिणं षष्ठिः पुत्रसहस्राणिं बिभिदुर्वसुधातलं ततः प्रागुत्तरां गत्वा सागराः प्रथितान् दिशं रोषादभ्यखनं सर्वे पृथिवीं सगरात्मजाः ते तु सर्वे महात्मानः ते तु सर्वे महात्मानः भीमवेगा महाबलाः भीमवेगा महाबलाः ददृशुः कपिलं तत्र ददृशुः कपिलं तत्र वासुदेवं सनातनं हयं च तस्य देवस्य अयं च तस्य देवस्य चरन्तमविदूरतः चरन्तमविदूरतः प्रहर्षमतुलं प्राप्ताः सर्वे ते रघुनन्दन सर्वे ते रघुनन्दन ते तु सर्वे महात्मानः भीमवेगा महाबलाः ददृशुः कपिलं तत्र वासुदेवं सनातनम् अयं च तस्य देवस्य चरन्तमविदूरतः प्रहर्षमतुलं प्राप्ताः सर्वे ते रघुनन्दन. All those high-minded and exceedingly mighty princes, possessed of tremendous speed, actually beheld there the eternal Lord Vishnu manifested in the form of sage Kapila, as well as a horse grazing not very far from that glorious sage, on which they all experienced incomparable joy. O son of Raghu, te tu sarve mahatmanaha भीमवेगा महाबलाः ददृशुः कपिलं तत्र वासुदेवं सनातनं हयं च तस्य देवस्य चरन्तमविदूरतः प्रहर्षमतुलं प्राप्ताः सर्वे ते रघुनन्दन ते तं यज्ञहनं ज्ञात्वा क्रोधपर्याकुले क्षणाः खनित्रलाङ्गलधराः नानावृक्षशिलाधराः अभ्यधावन्त संक्रुद्धाः तिष्ठ तिष्ठेति चाब्रुवन् अस्माकं त्वं हितुरगम् यज्ञियं हृतवानसि ते तं यज्ञहनं ज्ञात्वा क्रोधपर्या खन्नित्रलाङ्गलधरा नानावृङ्कृत अस्माकं त्वं हितुरगम् यज्ञिनौ हृतवानसि. Thoughtlessly suspecting him to be the man who had interrupted the sacrificial performance by stealing away the sacrificial horse, they felt enraged and rushed towards him with their eyes bedimmed through anger, carrying spades and plows and various kinds of trees and rocks, and said, "Stop, stop! You alone have stolen our sacrificial horse." ते तं यज्ञहनं ज्ञात्वा क्रोधपर्याकुले क्षणाः खनित्रलाङ्गलधराः नानावृक्षशिलाधराः अभ्यधावन्त संक्रुद्धाः तिष्ठ तिष्ठेति चाब्रुवन्
अस्माकं त्वमितुरगं यज्ञियं कृतवानसि दुर्मेधस्त्वं हि सम्प्राप्तान् दुर्मेधस्त्वं हि सम्प्राप्तान् विद्धि नः सगरात्मजान् विद्धि नः सकरात्मजान् श्रुत्वा विद्धि नः तद्वचनं तेषां सकरात्मजान् श्रुत्वा तद्वचनं तेषाम् श्रुत्वा तद्वचनं तेषाम् कपिलो श्रुत्वा रघुनन्दन तद्वचनं तेषाम् कपिलो रघुनन्दन कपिलो रघुनन्दन रोषेण कपिलो महताविष्टः रघुनन्दन रोषेण महताविष्टः हुङ्कारमकरोत् तदा हुङ्कारमकरोत् तदा ततस्तेनाप्रमेयेण ततस्तेन प्रमेयेण कपिलेन महात्मना कपिलेन महात्मना भस्मराशीकृताः सर्वे भस्मराशीकृताः सर्वे काकुत्स्थसगरात्मजाः काकुत्स्थसगरात्मजाः ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये वाल्मीकीये आदिकाव्ये बालकाण्डे ४ सर्गः हरि ओम् तत्सत् बालकाण्डे 40 सर्गः हरि ओम् तत्सत् दुर्मेधस्त्वं हि सम्प्राप्तान् विधिनः विद्धि not विधि विद्धि विद्धि न विद्धिनः सकरात्मजान् श्रुत्वा तद्वचनं तेषां कपिलो रघुनन्दन रोषेण महताविष्टः हुङ्कारमकरोत् तदा ततस्तेनाप्रये ततस्तेनाप्रमेयेण कपिलेन महात्मना भस्मराशीकृता सर्वे काकुत्स्थसगरात्मजाः ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 40 सर्गः हरि ओम् तत्सत्. Excellent. Thank you, Nikhila ji. Indeed, you know us to be the sons of Sagara, arrived in a body, O evil-minded one, seized with fury to hear that threat of theirs, O son of Raghu. Kapila forthwith uttered the sound hum, expressive of contempt. The very next moment, the sons of Sagara were all burnt and reduced to a heap of ashes by that high-souled sage Kapila of immeasurable glory. Thus ends the canto 40 in Balakanda of glorious Ramayana of Valmiki, the work of Rishi and the oldest epic. Durmedhastvam hi sampraptan viddhinas sagaratmajan shrutva tadvachanam tesham kapilo raghunandana roshena mahatavishtah हुङ्कारमकरोत् तदा ततस्तेना प्रमेयेण कपिलेन महात्मना भस्मराशीकृताः सर्वे काकुत्स्थसगरात्मजाः ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 40 सर्गः हरि ओम् तत्सत् श्री सीतारामचन्द्रार्पणमस्तु. With his krupa, somehow he didn't make our New Year day flop, and he got the chapter somehow completed and gave us this internet connection for a while, uninterrupted, we should only say. But I think we should not continue and stress ourselves. We'll continue in the next session, next Sunday. Hopefully the internet gets better. I've bought a booster, I've done everything, but now today is the electricity problem that's happening. Never mind. And probably we should have more bhav in the Shanti mantras and invoke all the Deva Devatas to keep our class uninterrupted.
Probably next week I'll insist that so that everybody will have the same bhav when we start the Shanti mantras, so that there is a peace into our class. It should go Vignarahit is all that I would ask from the Lord. If it's not there, we just can't connect, and we need this uninterrupted flow. Om Purnamadah Purnamidam Purnat Purnamudachyate Purnasya Purnamadaya Purnamevavashishyate. Om Shanti Shanti Shanti. Harihi Om Shri Gurubhyo Namaha. Harihi Om Shri Sita Ramachandrarpanamastu. Hari Om, everyone. Thank you for joining, and forgive me for this interrupted class with this such a bad internet. I'm so sorry. Hari Om, everyone. Varshaji. Thank you. Thank you, Varshaji. Hari Om. Thank Thank you, Varshaji. you, Sri Hari.